ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिवन्तो श्रूयमाणोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कृदन्ते कृत्यप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे द्वितीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे सर्वादौ अस्माभिः तत्र सूत्रं पठितं तव्यत्तव्यानीयरः इति। तत्रोक्तं धातोः एते प्रत्ययाः स्युः, नाम धातोः एते नाम एते त्रयः ये सन्ति अत्र तव्य इति प्रत्ययः, तव्यत् इति प्रत्ययः, अनीयर् इति च प्रत्ययः, एते त्रयः प्रत्ययाः भवन्ति इति उक्तं। ततः उक्तं तकाररेफौ स्वरार्थौ, नाम प्रकृते तव्यति तकारः अनीयर् इत्यत्र च यः रेफः सः स्वरार्थः भवति। अपि च एते प्रत्ययाः कृत्यप्रत्ययाः सन्ति इति कृत्वा भावे कर्मणि च भवन्ति इति तत्र अस्माभिः एधितव्यम् एधनीयं त्वया इति रूपद्वयं दृष्टं। तत्रोक्तं भावे औत्सर्गिकम् एकवचनं तत्र भवति इति। अपि च क्लीबत्वं च नपुंसकलिङ्गत्वं च तत्र भवति इत्युक्तं। कर्मणि तु चेतव्यश्चयनीयो वा धर्मस्त्वया इति उदाहरणान्तरम् अत्र दृष्टं। ततः अनन्तरं तत्र वार्तिकं पठितं वसेस्तव्यत्कर्तॄणि च इति। वस इति धातोः तव्यत् इति प्रत्ययः भवति, अयं कर्तरी भवति, कृत्यप्रत्ययश्चेदपि कर्तृर्थे भवति, नित्यं च तस्य अतिदिश्यते, अतः वसतीति वास्तव्यः इति उदाहरणं तत्र अस्माभिः साधितं। तदनन्तरं वार्तिकान्तरं पठितं केलिमर उपसङ्ख्यानम् इति। नाम अत्र कृत्यप्रत्ययेषु केलिमर इत्येतस्य प्रत्ययस्यापि उपसङ्ख्यानं भावकर्मणोः अर्थयोः कर्तव्यम् इत्युक्तं। पचेरिमाः माषाः, पक्तव्याः माषाः इति अर्थः। इति तु कर्मणि एव केलिमर इति अस्ति। भिदेलिमाः सरलाः, भेत्तव्याः इति अपि च अत्र केलिमर् इति कर्मणि प्रत्ययः भवति इति। वसेस्तव्यत्कर्तॄणि इत्यत्र उक्तः विषयः तु अत्र नान्तर् भवति, नाम अयं केलिमर् कर्तरी न भवति, भावे वा कर्मणि वा भवति भावः। मूले तु यदुक्तं कर्मणि प्रत्ययः, नाम एतदुदाहरणद्वये कर्मणि प्रत्ययः, पचेरिमाः भिदेरिमाः इत्यत्र च। ततः उक्तं वृत्तिकारस्तु कर्मकर्तरी चायमिष्यते इत्याह, तद् भाष्ये विरुद्धं, नाम भाष्ये तथा नास्ति, अतः तद् नाङ्गीकर्तव्यम् इति। ततः अग्रे तत्र कृतप्रत्ययसम्बद्धा काचित् णत्वव्यवस्था अस्माभिः कतिभिश्चित् सूत्रैः पठिता। तत्र कृत्यचः इति सूत्रं पठितम्। उपसर्गस्थात् निमित्तात् परस्य अचः उत्तरस्य कृत्स्थस्य नस्य णत्वं स्यात् इति अर्थः दृष्टः। प्रयाणीयम् इति उदाहरणं तत्र दृष्टं। ततः अचः किं प्रमग्नः इति प्रत्युदाहरणं तत्र दृष्टं। पुनः अग्रे वार्तिकं पठितं निर्विण्णस्योपसङ्ख्यानम् अचः परत्वात् अभावात् अप्राप्ते वचनम् इति। नाम कृत्यचः इत्यनेन सिद्ध्यति इति कृत्वा इदं वार्तिकमत्र आरब्धम्। तत्र परस्य णत्वं पूर्वस्य ष्टुत्वं, नाम परः यः नकारः भवति क्तप्रत्ययस्य तकारस्य स्थाने यः नकारः भवति तस्य तु णत्वं भवति निर्विण्णस्य उपसङ्ख्यानम् इत्यनेन। णत्वे नाम एकेण तत्र एकस्मिन्
टवर्गस्थे वर्णे लब्धे ततः ष्टुत्वेन पूर्वनकारस्यापि णकारः भवति निर्विण्णः इति प्रयोगः सिद्धः भवति इति अस्माभिः पठितम्। तदनन्तरम् अग्रे सूत्रं पठितम् अणेर्विभाषा इति। अस्य सूत्रस्य तत्र अर्थः दृष्टः अस्माभिः। उपसर्गस्थान्निमित्तात् परस्य ण्यन्ताद् विहितः यः कृत् तत्स्थस्य न सिणो वा स्यात् इति प्रयापनीयम् इति विहितविशेषणत्वमत्र स्वीक्रियते इति कृत्वा तस्य विशिष्टं प्रयोजनं भवति। विहितविशेषणं किं? यका व्यवधाने यथा स्यात् प्रयाप्यमाणं पश्य इति। ततः णत्वे दुर उपसर्गत्वं न युक्तम्, णत्वे कर्तव्ये दुरः उपसर्गत्वं न भवति। तद् वार्तिकं पूर्वमस्माभिः यत् पठितं दुरश्चत्वणत्वयोरुपसर्गत्वप्रतिषेधो वक्तव्यः इति। तेन दुर्यानं दुर्यापनम् इत्यादौ णत्वं न भवति इति भावः। तदनन्तरम् अस्माभिः हलश्चेजुपधात् इति सूत्रं पठितं। हलादेः इजुपधात् कृन्नस्य आचाः परस्य णो वा स्यात् इति उदाहरणं दृष्टं। प्रकोपनीयम् इति उदाहरणद्वयं तत्र दृष्टं। हलः किं? प्रोहणीयम्। अयं हलादिर्न भवति धातुः, अतः विकल्पेन न परन्तु नित्यते एव भवति। ऊह धातोः सन्दर्भे प्रोहणीयम् इत्येव भवति। ततः इजुपधात् किं? प्रवणीयम्। अत्र इजुपधत्वं न भवति, अतः नित्यमेव णत्वं भवति। अतः अग्रे अस्माभिः सूत्रं पठितम् इजादेः सनुमः। सनुमश्चेत् भवति तर्हि इजादेः हलन्ताद् विहितः यः कृत् तत्स्थस्यैव इति नियमार्थमिदं सूत्रम् अस्माभिः तत्र पठितम्। ततः प्रेङ्खणीयम् इति उदाहरणम् अस्माभिः साधितम्। अत्र इजादेः किमिति दलकृत्यं स्फुटीकृतं। मगिसर्पणे इत्येतस्य प्रगमनीयम् इति भवति। अतः धातुः अत्र इजादिर्नास्ति। ततः उक्तम् नुं ग्रहणम् अनुस्वारोपलक्षणम् अस्ति अत्रापि। अड्गुवाङ्नुं व्यवायेपि इत्यत्रापि तथैव। तत्कारणात् क्रेन्वनम् इत्यादिषु नुमा व्यवधानेन णत्वं न भवति। यत्र अयं नुम् अनुस्वाररूपं प्राप्नोति तत्रैव भवति। ततः उक्तम् इह तु स्यादेव प्रोम्भणम् इति। प्रकृते तु उम्बधातोः स्वाभाविकः अनुस्वारः भवति। तस्य अनुस्वारस्य परसवर्णत्वात् मकारः लभ्यते इति कृत्वा प्रकृते तु णत्वं भवत्येव इति। एतावान् विषयः अस्माभिः गते पाठे पठितः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थं तत्र आसन्। सनुमश्चेदिति कृत्स्थस्येवेत्यनन्तरं णत्वम् इति शेषः। प्रेङ्खणीयमिति इखधातुरिदित्वात् सनु ननु इवि प्रीणने इति धातोर्ल्युटि तस्यानादेशे प्रेन्वरमित्यत्रापि णत्वं स्यात्। सनुमोऽस्य इजादित्वाद्धलन्तत्वात् चेत्यत आह नुङ्ग्रहणमित्यादि अनुस्वारश्च सर्व एव गृह्यते न तु नुं स्थानिक एव अभिशेषा। तदाह इहत्विति प्रोम्भणमिति इह उम्बधातुः स्वाभाविकानुस्वारवान् एव न तु नुं स्थानिकानुस्वारवान् इति भावः इति। एतावान् विशेषः अस्माभिः गते पाठे पठितः। अयम् एतावत्पर्यन्तः व्याख्याभागः अस्माभिः गते पाठे पठितः। अयम् अस्मत्क्रमे द्वितीयः पाठः कृदन्ते कृत्यप्रकरणस्य प्रवृत्तः अभूत्। अधुना अस्माकं क्रमे कृदन्ते कृत्यप्रकरणस्य अस्य तृतीयः पाठः तत्र आरब्धो भवति। अत्र अस्माभिः इदानीम् अग्रिमं सूत्रं पठनीयं वर्तते। तत्र व्याख्याता सूत्रस्य एकदेशं पठति वानिंस इति। अयमपि
णत्वसम्बद्ध एव विशेषः वर्तते, अथवा इदं सूत्रमपि णत्वसम्बद्धमेव वर्तते। अतः पश्यामः अत्र के विशेषाः सन्ति, कानि च उदाहरणानि सन्ति इति। मूले सूत्रं समग्रं पठामः। वा निंसनिक्षनिन्दाम्, अव्यवहितं साक्षात् अग्रिममेव सूत्रम्, अष्टाध्याय्यमिदं वर्तते। तत्र वा इति अव्ययपदं भवति। निंसनिक्षनिन्दाम् इति षष्ठ्यन्तं, षष्ठीविभक्तेः बहुवचनान्तं भवति। निंसश्च निक्षश्च निन्द च, निंसनिक्षनिन्दः तेषां, निंसनिक्षनिन्दाम् इति अत्र प्रयोगः भवति। नाम इदं पदम् इतरेतरयोगद्वन्द्वयुक्तं भवति द्विभावः। अग्रे तत्र उच्यते कृत्यचः कृतीत्यनुवृत्तं, व्याख्याता कथयति कृत्यचः कृतीत्यनुवृत्तं, कृत्यचः इत्यत्तः इति वक्तव्यं वस्तुतः। इत्यस्मात् कृति इति अनुवृत्तं, अचः इति निवृत्तम्। अतः व्याख्यायां कृत्यचः नाम कृत्यचः इति न अथवा इत्यस्मात् इति अध्याहृत्य तत्र अस्याः व्याख्यातुः पङ्क्तेः स्पष्टता कर्तव्या। अग्रे उक्तम् अच इति निवृत्तम्, अचः इत्येतस्य तु निवृत्तिः अत्र जाता। तदाह किमाह येषां नस्य इति नस्येति मूले पश्यन्तु। येषां नस्य णो वा स्यात् कृति परे। येषां केषां ये अत्र परिगणिताः निंस इति निक्ष इति निन्द इति च, एवं खलु। तर्हि तत्र उदाह्रियते तव्यतः पक्षे प्रणिंसितव्यम् इत्यस्ति। प्रागुपसर्गपूर्वक निंस इति धातुः अयन् तद् णिसि चुम्बने इति भवति, इदित् भवति अयं धातुः। णोनः इत्यनेन णकारस्य नकारः भवति, इदित्वान्नं भवति। अतः प्रनिंसतव्य सेट् भवति इति कृत्वा इडागमः भवति प्रनिंसितव्य। प्रकृतसूत्रेण वा निंसनिक्षनिन्दां विकल्पेन णत्वं भवति। अतः प्रणिंसितव्यं प्रनिंसितव्यम् इति रूपद्वयम् अत्र भवति। सम्यक्। एवमेव तत्र मूले तु एकमेव उदाहरणं पश्यामः। अन्यद् धातुद्वयमादायापि अत्र उदाहरणम् अस्माभिः द्रष्टव्यम्। प्रागुपसर्गपूर्वकात् निक्ष धातुः यदि स्वीकृतः, णिक्षचुम्बने चुम्बनार्थकः धातुः भवति तर्हि तस्यापि तव्यति परतः प्रणिक्षितव्यं प्रनिक्षितव्यम् इति रूपद्वयम् अवगन्तव्यम्। एवमेव निन्द अर्थात् णिदि कुत्सायाम् इति धातुः पूर्वं पठितः वर्तते। तत्र तस्यापि णोनः इदित्वान्नुम् इति च भवति। अतः प्रागुपसर्गपूर्वकात् तव्यति परतः प्रणिन्दितव्यम् इति इटः पक्षे, क्षन्तव्यं प्रणिन्दितव्यमिति णत्वपक्षे, प्रनिन्दितव्यम् इति णत्वा भावपक्षे च रूपं भवति इति भावः। एवं खलु। तदेव अत्र उपसर्गादसमासे पिणोपदेशस्य इत्यनेन नित्यदायणत्वं प्राप्तम् आसीत्, परन्तु प्रकृतसूत्रेण अत्र धातोः नाम प्रकृते णत्वस्य विकल्पः उच्यते इति अयं कश्चन विशेषः प्रकृते वर्तते। प्रकृतसूत्रगतः अयं विशेषः भवति इति भावः। इदानीम् अग्रे णत्वस्य निषेधः पठनीयः अस्ति। तदर्थं व्याख्याता तत्र इङ्गितं करोति। न भा भू, मूले सूत्रं पठामश्चेत् न भा भू पू कमि गमिप्यायीवेपाम् इति वर्तते। तत्र न इति अव्ययपदम्,
भा भू पू कमि गमि प्यायि वेपाम् इति तत्र षष्ठीविभक्तेः बहुवचनान्तम् इदं पदं भवति। सम्यक्। तत्र न इति नैव तत्र समस्तपदस्य बहभू इत्यादिकस्य विग्रहः भाश्च भूश्च पूश्च कमिश्च गमिश्च प्यायिश्च वेप्च भाभूपू गमि गमि प्यायि व्या कमि गमि प्यायि वेपः तेषां भापू कमि गमि प्यायि वेपाम् इति इतरेतरयोगद्वन्द्वः अत्र द्रष्टव्यः अवगन्तव्यः। एवं खलु। तत्र कृत्यचः इति अनुवर्तते। रसाभ्यां नोणस्वानपदे इत्यतः रसाभ्यां नोणः इति अनुवर्तते। अडकुवाङ्मं व्यवाये अपि इति सूत्रम् अनुवर्तते। उपसर्गात् इति च अनुवर्तते एवं खलु। उपसर्गादसमासे पिणोपदेशस्य इत्यस्मात् उपसर्गात् इत्यपि लभ्यते इति भावः। व्याख्याता किं कथयति इति पश्यामः। प्रभानीयं साक्षात् सः तु उदाहरणमेव स्पृशन् अस्ति। मूले शेषपूर्णेन सूत्रार्थः यः उक्तः अस्ति तम् एकवारं पश्यामः। किमुक्तम्? एभ्यः कृन्नस्यणो न एते ये भापू इत्यादयः ये धातवः अत्र परिगणिताः वर्तन्ते एतेभ्यः परतः कृन्नकारः नाम कृतशून्यकः प्रत्ययः यः तस्य अंशः अथवा तस्य अवयवविशेषः यः नकारः तस्य नकारस्य णत्वं न भवति इत्युच्यते। कृन्नस्य णो न इति व्याख्याता कथयति। प्रभानीयम् अस्ति खलु मूले प्रभानीयं भा धातोः इदम् उदाहरणं। भा दीप्तौ इति पठितः खलु धातुः। कथयति यः कृत्यचः इति प्राप्तं नत्वं नेति भावः। कृत्यचः इत्येतस्य निमित्तानि प्रकृते वर्तन्ते तथापि प्रकृते णत्वं न भवति इत्यर्थः। सम्यक्। ततः अग्रे मूले उदाहरणं पश्यामः। प्रभवनीयं भूधातोः इदम् उदाहरणम् अनीयरि सति प्रभवनीयम्। अत्रापि सर्वाणि निमित्तानि सन्ति। कृत्यचः इत्येतस्य कृते तथापि प्रकृतसूत्रेण निषेधः क्रियते। णत्वं प्रकृते न भवति इति विशेषः। अग्रे अस्ति पू इति धातुः। एवं खलु। तत्र वार्तिकम् अस्ति पूयः धातोः विषये। कथयति व्याख्या पूय एव इह ग्रहणमिष्यते। पूय पवने इत्यर्थे यः ङित् धातुः वर्तते तस्य एव अत्र ग्रहणं भवति इति वार्तिकम् अस्ति। अतः तत्र प्रपवनीयः इत्येव उदाहरणम् अवगन्तव्यम्। मूले कथयति पूङ् अस्तु प्रवपणीयः सोमः। पूङ् यः धातुः वर्तते तस्य तु अत्र ग्रहणं नास्ति ङितः। तत्र तु प्रवणीयः इति णत्वं भवत्येव इति भावः कृत्यचः इत्यनेन। एवं खलु। ततः अग्रे अत्र किञ्चन वार्तिकम् अस्ति। वार्तिकेन कश्चन विशेषः उच्यमानः अस्ति। पठामः। वार्तिकमस्ति ण्यन्तभादीनाम् उपसङ्ख्यानम्। ण्यन्तभादीनां षष्ठ्यन्तं भवति उपसङ्ख्यानम् इति तत्र प्रथमान्तं भवति। तत्र प्रभापनीयं नाम अर्थः कः वार्तिकस्य? ण्यन्ताश्चासौ भादयश्च अण्यन्तभादयः तेषां ण्यन्तभादीनाम् इति। कोऽर्थः इति चेत् ण्यन्ताः सन्ति ये भादयः एते वार्तिके धातवः भा पू कं गं प्यायि इत्येते एतेषाम् उपसङ्ख्यानं कर्तव्यम् इति भावः। एवं खलु। तत्र
सूत्रे तु नभः भूः पूः कमिकमि व्यायु वेपाम् इति सामान्यतया धातवः निर्दिष्टाः। अण्यन्तानां विषये नोक्तं, परन्तु अण्यन्तानाम् अपि तत्र णत्वनिषेधः स्यात् इति तत्र वार्तिककृता उक्तम्। सम्यक्। तत्र उदाहरणं प्रभापनीयम् इति। भाधातोः णिचि सति पुगागमः भवति प्रभापनीयमिति णिन्तस्य णिन्तात् परतः विद्यमानस्य कृतः नकारस्य अपि प्रकरणत्वं निषिध्यते। अतः प्रभापणीयम् इत्येव भवति। प्रभापनीयम् इति तु न भवति इति भावः। एवमेव अत्र अन्यानि अपि उदाहरणानि द्रष्टव्यानि। यतः अग्रे तत्र कमि इति धातुः वर्तते खलु, तस्य तत्र प्रकमनीयम् इति उदाहरणं। णिचीयति तर्हि प्रकामनीयम् इति भवेत्। ततः गमधातुः भवति प्रगमनीयम्। णिचि चेत् णिचि अपि प्रगमनीयम् इत्येव ह्रस्वः भवति खलु। एवं खलु, तत्रापि णत्वं न भवेत्। प्यायी इत्येतस्य चेत् प्रप्यायनं ल्युड् प्रत्ययः अपि गृहीतुं शक्यते। अनियर एव ग्राह्यः इति नास्ति। प्रप्यायनं प्यायि वेपां वेपधातुः अस्ति प्रवेपनम् इति। ततः ण्यन्तत्वेन अपि अत्र णत्वस्य निषेधः अवगन्तव्यः एव इति इमानि उदाहरणानि प्रकृते भवन्ति। सम्यक्। ततः अग्रे कथयति, मूले किं कथयति? क्षायः शस्य यो वा इत्युक्तं णत्वप्रकरणोपरि तद्बोध्यम् इति कथयति। णत्वप्रकरणेऽपि इति नास्ति, णत्वप्रकरणोपरि तद्बोध्यम् इत्यस्ति। पूर्वोक्तं खलु, नाम क्षायः शस्य यो वा, नाम क्षाय इति यः आदेशः तस्य शकारस्य चक्षिङ् इत्येतस्य स्थाने खलु अयम् आदेशः भवति। क्षाय इति यः आदेशः तस्य शकारस्य यकारादेशः विकल्पेन वक्तव्यः। एवं खलु। अयं विषयः पूर्वम् उक्तः आसीत्। भवन्तः स्मरेयुः। चक्षिणः ख्याय इत्यत्र उच्यते। तत्र चक्षिकः ख्याय वा लिटि इति खलु उच्यते। तत्र मूले एव उक्तं किं वालिटि इत्यत्र। अत्र भाष्ये क्षादिरयमादेशः इति। नाम भाष्ये अयम् आदेशः क्षादिः वर्तते। नाम क्षादिरयम् आदेशः इत्युच्यते। नाम क्षाय इति अस्ति अयम् आदेशः, ख्याय इति नास्ति। अपि च तत्र असिद्धकाण्डे, तत्रैव उक्तं पूर्वम् अदादिगणे, असिद्धकाण्डे शस्य यो वा इति स्थितम्। एवं खलु। तत्र पूर्वत्रासिद्धम् इति अधिकारे क्षायः शस्य यो वा वक्तव्यः इति स्थितम् इति तत्र पठ्यते। नाम पूर्वत्रासिद्धम् इति अधिकारे इदं वार्तिकं पठ्यते। तेन किं? तेन तत्र उक्तं, तेन पुङ्ख्यानम् इत्यत्र यत्त्वस्य असिद्धत्वात् पुमः खय्यं परिधि रुत्वं नेति हलसन्धिनिरूपणे प्रपञ्चितम् आसीत्। सम्यक्। तर्हि अत्र किमुच्यमानमस्ति इति चेत् पश्यन्तु, क्षायः शस्य यो वा इत्युक्तं णत्वप्रकरणोपरि तद्बोध्यं। नाम तत्र त्रिपाद्याम् अष्टमाध्यायस्य चतुर्थे पादे णत्वप्रकरणं यद् वर्तते तद् णत्वप्रकरणानन्तरं, णत्वप्रकरणस्य समाप्तेः अनन्तरं ख्यायः शस्य यो वा बोध्यं। सम्यक् कथयति। यत्त्वस्य असिद्धत्वेन, तर्हि इदानीं णत्वप्रपञ्चनानन्तरम् इदं यत्त्वम् अस्ति इति सम्पन्नं खलु।
तर्हि णत्वप्रकरणानन्तरम् इदं यत्त्वं यदि अस्ति तर्हि णत्वस्य दृष्टौ इदं यत्त्वम् असिद्धं खलु त्रिपाद्यामपि पूर्वं प्रति परशास्त्रस्य असिद्धत्वं भवति इति खलु उक्तं। तर्हि यत्त्वं यदि असिद्धत्वं तर्हि णत्वविधेः दृष्टौ तत्र यकारः नास्ति, शकारः एव अस्ति। सम्यक्। अतः तदेव कथ्यते अग्रे मूले पश्यन्तु, यत्त्वस्य असिद्धत्वेन शकारव्यवधानान् णत्वम् इति। एवं खलु व्याख्याता कथयति, तत्र मूले उदाह्रियते प्रख्यानीयं। तत्र व्याख्याता कथयति, इह यत्त्वस्य असिद्धतया शकारेण व्यवधानात् कृत्यचः इति णत्वं नेति भावः। कृत्यचः इत्यनेन णत्वं न भवति इति उच्यते। समीचीनम्। अतः प्रख्यानीयम् इत्येव भवति, प्रख्यानीयम् इति न भवति इति भावः। अतः युक्त्या अत्र णत्वं वार्यते इति भावः। सम्यक्। ततः अग्रे प्रख्यायशस्य यो वा इति वार्तिकमादाय प्रख्यानीयम् इत्यत्रत्यः इति अत्रत्यः विषयः सम्पन्नः भवति। एवं कञ्चन णत्वविधिम् अथवा कांश्चन णत्वविधीन् अत्र उक्त्वा पुनः इदानीं कृत्यप्रपञ्चे प्रविशति ग्रन्थकारः। सम्यक्। तत्र सूत्रम् अग्रे पठ्यते। तत् सूत्रम् इत्थं वर्तते, कृत्यलुडो बहुलम् इति। तत्र कृत्यल्युटः इति प्रथमाविभक्तेः बहुवचनान्तं रूपं भवति। बहुलम् इति प्रथमान्तं भवति। कृत्यल्युटः इत्यत्र कथं विग्रहः इति चेत् कृत्याश्च ल्युट् च कृत्यल्युटः एवम् इतरेतरयोगद्वन्द्वः प्रकृते भवति। तत्र व्याख्याता कथयति, याभ्यः प्रकृतिभ्यः येषु अर्थेषु विहिताः के कृत्याः ल्युट् च ततः अन्यत्रापि स्युरित्यर्थः। एवं खलु। इदानीं कृत्याः धातुभ्यः विहिताः, भावे कर्मणि च विहिताः। एकः अपवादः पूर्वं पठितः, वसेस्तव्यत् कर्तृनिच्च इति। परन्तु भावे कर्तरि एव एते भवेयुः इति नास्ति। ततः भिन्ने अर्थे अपि भवितुमर्हन्ति बहुलग्रहणसामर्थ्यात्। उक्तं खलु, ततोऽन्यत्रापि स्युरित्यर्थः। एवं खलु। तर्हि उदाह्रियते, ततः अन्यत्र नाम क्व, किं तादृशम् उदाहरणं स्यात् इति चेत् तत्र उदाह्रियते, स्नान्त्यनेन स्नानीयं चूर्णम् इति। व्याख्याता कथयति, करणे अनीयर्, प्रकृते करणार्थे अनीयर् भवति इति भावः। अनेन स्नान्ति नाम अनेन नाम अस्य लेपनादिकं कृत्वा स्नानं कुर्वन्ति इति भावः। करणञ्च नाम किं भवति इति वयं जानीमः। साधकतमं करणं, तर्हि प्रकृते क्रियासिद्धौ क्रियायाः सिद्ध्यर्थं साधकतमं सहायकतमं भवति चूर्णं नाम स्नानक्रियायाः निष्पादनाय। यद्यपि अन्यानि अपि करणानि तत्र भवन्ति जलादीनि, परन्तु इदमपि भवत्येव। अतः प्रकृते अत्र पूर्वम् उक्तत्वादपि नाम भावे करणे च कृत्याः भवन्ति, तथापि प्रकृते कृत्याः न भवन्ति। प्रकृते कृत्यः अयम् अनीयर् भावे कर्मणि वा न भवति, परन्तु करणार्थे प्रकृते अनीयर् वर्तते। स्नानीयं चूर्णम् इत्यत्र। एवमेव अन्यदुदाहरति, व्याख्याता तत्र इङ्गितं करोति, दानीय इति मूले पश्यन्तु, दीयते अस्मै
दानीयो विप्रः कथयति सम्प्रदाने अनीयर् इति। नाम प्रकृतिसम्प्रदानार्थे अनीयर् इति प्रत्ययः वर्तते इति भावः। एवं खलु। ततः अग्रे व्याख्यात्र अत्र कश्चन विशेषः उच्यमानः अस्ति। किं कथयति, भाष्ये तु कृतो बहुलमिति वक्तव्यम् इत्युक्त्वा पादाभ्यां ह्रियते पादहारकः। नाम केचन कृतः अपि अपेक्षिताः वर्तन्ते। कृत्यास्तु कृतसंज्ञां भजन्ते एव, परन्तु कृतः अपि केचन अपेक्षिताः वर्तन्ते ये कर्तृर्थात् भिन्नार्थे प्रयोगं लक्ष्यीकृत्य प्रवृत्तिम् अर्हेयुः। यथा पादाभ्यां ह्रियते पादहारकः, कर्मणि णुल्। प्रकृते पाद इति उपपदपूर्वकतया ह्रियधातोः णुल् इति प्रत्ययः कर्तरि न भवति, परन्तु कर्मणि भवति इति अस्य प्रयोगस्य सिद्धिः। कृतो बहुलम् इति सूत्रं, नाम कृतो बहुलम् इति वक्तव्यं, नाम कृत्य लुटो बहुलम् इति अपेक्षया कृतो बहुलम् इति वक्तव्यम् इति उक्तं। तत्र ल्युटः अपि ग्रहणं भविष्यति, कृत्यानामपि ग्रहणं भविष्यति बहुलत्वकोटौ। अग्रे श्वोऽग्निना आधास्यमानेन। प्रकृत उदाहरणे, नाम भाष्ये इदं यद् उदाहरणं दत्तमस्ति, श्वोऽग्निना धास्यमानेन, श्वः अग्निना आधास्यमानेन। अत्र किं कथयन्नस्ति, अनद्यतने भविष्यति लृडित्युदाहृतम्। एवं खलु। तत्र प्रकृते आधास्यमान इति शब्दे शानच प्रत्ययः अस्ति खलु, सः कृतप्रत्ययः अस्ति। सः कस्य स्थाने, लृटः स्थाने अत्र विहितः वर्तते। एवं खलु। लृटः सद्वा इति अस्ति खलु, तौ सत्, नाम शतृशानचौ इत्यनयोः सत् इति संज्ञा अपि अस्ति। अतः तौ सत् तौ सत् इति सत्संज्ञा लृटः सद्वा, लृटः स्थाने सत्, अर्थात् शत्रादेशः शानजादेशः च भवति। नाम अत्र प्रकृते अयं लृट् यः वर्तते सः अनद्यतने भविष्यति वर्तते। लृट् अस्ति अत्र इति कथं ज्ञायते, यतः लृटः स्थाने शान च विहितः वर्तते इति भावः। एवं खलु। अतः पश्यन्तु, भविष्यति लृट् अस्ति अयं शान च प्रकृते। तर्हि एते तु कर्तरि एव खलु भवन्ति। कथम् अन्यत्रापि अर्थे इदम् अस्ति इति चेत् कृतो बहुलमिति वक्तव्यम् इति भाष्यवचनं पुरस्कृत्य इदमुच्यते इति भावः। एवं खलु। तत्र अयं विशेषः भवति। ततः भाष्ये यद्यपि अत्र अन्यानि अपि उदाहरणानि प्रदत्तानि सन्ति, श्वः सोमेन यक्ष्यमाणेन इति एकम् इतोपि उदाहरणं दत्तमस्ति। तत्रापि तदेव आधास्यमानेन इति वदेव अनद्यतने भविष्यति लृट् इति उदाहरणं प्रदत्तं वर्तते इति अस्माभिः ज्ञातव्यम्। समीचीनम्। इति कश्चन विशेषः कृत्यलुटो बहुलमित्यत्रत्यः भवति। एवमेव अग्रे अपि अर्थान्तरम् अथवा प्रयोगान् दृष्ट्वा अस्माभिः अर्थान्तरे अत्र विधानं द्रष्टव्यं भवति, अवगन्तव्यं वा भवति इति भावः। समीचीनं। ततः अग्रिमं सूत्रम् अधुना पश्यामः। अग्रे सूत्रं भवति, पुनः प्रथमं पादं प्रति प्रविष्टः ग्रन्थकारः। कृत्यलुटो बहुलमिति तु तृतीयाध्यायस्य तृतीयपादे भवति। त्रयोदशोत्तरशततमं सूत्रम्। अचोयत् इति अग्रिमं सूत्रं यदस्ति तत्तु 97तमं सूत्रं प्रथमस्य पादस्य वर्तते। अचोयत्, तत्र अचः इति पञ्चम्यन्तं पदं भवति, यत् इति च प्रथमान्तं पदं भवति। तत्र
आम् धातोः प्रत्ययः परश्च एते अधिकाराः लभ्यन्ते। अपि च अचः धातोः इत्येतस्य विशेषणमस्ति, अतः तदन्तविधिः प्रकृते भवति। अतः सूत्रार्थः लभ्यते अजन्तात् धातोर्यत् स्यात्। अजन्तः यदि धातुः तर्हि तस्मात् यत् इति प्रत्ययः भवति। कृत्यप्रत्ययः अयं सामान्येन भावकर्मणोः अर्थे भवति। ची धातोः यत् चेयं, जी धातोः यत् जेयम्। एवं खलु प्रकृते यति परतः धातोः गुणः भवति। सार्वधातुकार्धधातुकयोः इत्यनेन गुणः भवति। अतः चेय जेय विभक्तिकार्ये कृते सति चेयं जेयं। कर्मणि अयं प्रत्ययः। पुल्लिङ्गे चेयः जेयः, स्त्रीलिङ्गे चेया जेया इत्यादीन्यपि उदाहरणानि अत्र अस्माभिः अवगन्तुं शक्यानि। समीचीनम्। अग्रे कथयति अज्ग्रहणं शक्यम् अकर्तुम् इति कथयन् अस्ति। तत्र कुतः नाम अचः इत्येव सूत्रं भवतु। अजग्रहणं कुतः त्यक्तव्यम्, अत्र का युक्तिः, किमर्थमिदम् उच्यमानम् अस्ति तद् द्रष्टव्यं। कथयति शक्यमकर्तुम् इति ऋहलोर्ण्यत् इति ऋहलन्तात् विशिष्य ण्यतः विहितत्वेन हलन्तेभ्यः यत् प्रत्ययस्य अप्रवृत्तिः इत्यर्थः। एवं खलु इति कथयति। अवगतं खलु? नाम सूत्रम् अचो यत् इति न कर्तव्यं, यत् एतावदेव कर्तव्यं। सामान्येन विधिः कर्तव्यः यत् इति। एवं खलु? यतः ऋहलोर्ण्यत् इति पठिष्यते अचिरेण सूत्रं। तत्र ऋकारान्तेभ्यः हलन्तेभ्यः च यत् प्रत्ययस्य अप्रवृत्तिः भविष्यति, ण्यतः एव प्रवृत्तिः भविष्यति। ऋकारान्ताः हल्भिन्नाः च सन्ति ये अन्ये धातवः चि जि इत्येते इत्यादयः, तेभ्यस्तु यतः प्रवर्तनं भविष्यत्येव। यत् इति सूत्रिते एव इति भावः। वासरूपविधिस्तु स्वरूपत्वान् न भवति। यतः अपि य इति एव शब्दः अवशिष्यते, ण्यतः अपि य एव शब्दरूपः प्रत्ययः अवशिष्यते। अर्थात् यकाराकारसङ्घातरूपः एव प्रत्ययः उभयत्रापि अवशिष्यते। अतः वासरूपविधिः तत्र न भवति इति उच्यते। अग्रे उच्यते व्याख्याता कथयति योगविभागोऽप्येवमिति। तत्र कथयति व्याख्याता कर्तुम् अशक्यः इत्यर्थः। एवं खलु? नाम कस्य योगविभागस्य विषये अत्र उच्यमानं वर्तते इति चेत् तव्यत्तव्यानीयरः इति सूत्रमस्ति खलु, इतः साक्षात् पूर्वं। तदनन्तरम् अचो यत् इति अस्ति इति योगविभागः न कर्तव्यः, नाम सूत्रद्वयं न कर्तव्यं। तव्यत्तव्यनीयरयतः तव्यतव्यनीयर्यतः इति किमपि एकमेव सूत्रं कृतम् इति भावः। कथयति व्याख्याता कुत इत्यत आह तव्यदादिष्वेवेति। मूले उक्तवान् खलु तव्यदादिष्वेव यतोपि सुपटत्वात्। नाम गतसूत्रे तव्यदादिष्वेव यत् इत्यपि पठनीयः इति भावः। तदेव कथयन् अस्ति अग्रे व्याख्याता तव्यत्तव्यानीयर्यतः इत्येकसूत्रत्वेनैव पठितुं शक्यत्वादित्यर्थः इति कथयति। इति एतावान् विशेषः अचो यत् इति सूत्रस्थः वर्तते। तथापि पश्चात् अन्ततः तु अस्माभित्थमेव उच्यते ऋषिः स्वतन्त्रः वर्तते स्वेच्छानुसारम् अथवा स्वविशिष्टेन क्रमेण सूत्राणां रचने। समीचीनं। ततः
अग्रिमं सूत्रम् अधुना वयम् अत्र पठामः। अग्रे सूत्रं वर्तते ईद्यति इत्यस्ति। इदानीं षष्ठं सूत्रम् अत्र अपेक्षानुसारं पठन् अस्ति, अर्थात् षष्ठाध्यायस्थं। तत्र ईत् इति प्रथमं पदं प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं वर्तते। यति इति सप्तम्यन्तं, सप्तमी विभक्तेः एकवचनान्तं भवति। सम्यक्। तत्रोच्यते आम्, यति परे आतः ईत् स्यात्। आतः इति कुतः अनुवृत्तं तद्व्याख्याता कथयति। आत इति आतो लोप इति च इत्यतस्तदनुवृत्तेरिति भावः। एवं खलु। तर्हि अग्रे उच्यते गुणः। गुणः भवति कथं पश्यन्तु, उदाहरणं पश्यामः। देयं ग्लेयं व्याख्याता कथयति। दाधातोः अचोयति इति यति आतः ईत्वे सार्वधातुकार्धधातुकयोः इति गुण इति भावः। सम्यक्। देय विभक्तिकार्ये कृते सति देयं कर्मणि अयं यत् वर्तते। नाम दा इत्यत्र यः आ तस्य इ भवति, दी य तदनन्तरं गुणः भवति। ततः कथयति ग्लेयं, कथयति ग्लैहर्षक्षये इति धातोः यति आदेचः, आदेच उपदेशेषति इति खलु सूत्रम्। इति आत्वे ग्ला य ईत्वे केन ईद्यति इत्यनेन ग्ली य गुणः अर्थात् सार्वधातुकार्धधातुकयोः इत्यनेन गुणः इति भावः इति उच्यते। समीचीनम्। ततः अग्रे तत्र उदाह्रियते। तकिशसीति मूले अस्ति खलु वार्तिकं, वार्तिकमुच्यते। उदाहरणं नाम ईद्यति इत्येतस्य विशेषस्तु उक्तः, इदानीं वार्तिकमुच्यमानमस्ति। तकिशसि, तकिशसि चति यति जनिभ्यो यद्वाच्यः। तत्र तकिशसि चति यति जनिभ्यः इति पञ्चम्यन्तं वर्तते, पञ्चमी विभक्तेः बहुवचनान्तं वर्तते। यद् इति प्रथमान्तं वर्तते, वाच्यः इत्यपि प्रथमान्तं वर्तते। समीचीनं। व्याख्याता कथयति तकिशसि चति यति जनि येषां पञ्चानां द्वन्द्वः, नाम धातवः एते सन्ति अत्र। इकानिर्देशः, इकानिर्देशः कृतः वर्तते एतेषां धातूनां। यद्वाच्यः नाम हलन्ताः सन्ति एते धातवः, तथापि अत्र यदेव अपेक्षितः इति कृत्वा वार्तिकेन प्रकृते सङ्ग्रहः क्रियते इति भावः। कथयति व्याख्याता कथयति ऋहलोर्ण्यत् इत्यस्यापवादः। हलन्तत्वात् प्रकृतेन णित् प्राप्तः खलु, अतः सः णिदपि अत्र न भवति, परन्तु यदेव भवति इति कृत्वा अयमपवादः आरब्धः वर्तते इति भावः। क्रमशः के धातवः अत्र सन्ति अस्माभिः पूर्वं पठितः, तान् अर्थसहितान् पठन् अस्ति अग्रे व्याख्याता। किं कथयति तकहसने शसुहिंसायां चते याचने यति प्रयत्ने जनी प्रादुर्भावे इति धातवः, एते अत्र इमे धातवः भवन्ति इति भावः। सम्यक्। अग्रे कथयति अत्र सर्वत्र अकर्मकेभ्यः भावे प्रत्ययः, नाम अकर्मकाः सन्ति एते धातवः। एवं यदि एते अकर्मकत्वपक्षे एतेभ्यः भावे प्रत्ययः, सकर्मकेभ्यस्तु कर्मण्यपि इति विवेकः। सम्यक्। अस्माभिः पूर्वं व्यवस्था पठितः खलु। यदा कर्मणः अकर्मिका क्रिया, कदाचित् सकर्मकाः धातवः अपि अर्थान्तरे सति अकर्मकाः सम्पद्यन्ते। धातोरर्थान्तरे वृत्तेः धात्वर्थेनोपसङ्ग्रहात् प्रसिद्धेरविवक्षात् कर्मणो कर्मिका क्रिया तत्सर्वं समर्थव्यं। तिङन्ते सः विचारः अस्माभिः विस्तरेण पठितः वर्तते। सम्यक्। इति विशेषः। तत्र एकमेकम् उदाहरणमपि प्रदत्तं वर्तते। तकधातोः यति तक्यं, शसधातोः च शस्यं, चतधातोः चत्यं, यतधातोः यति यत्यं, जन् धातोः यत्यम् इति वर्तते। अग्रे गच्छति ननु ननु अर्हे कृत्य त्रिचश्च इति अर्हेऽपि जनेः ण्यतापि
इति अर्हेऽपि जनेः ण्यता अपि जन्यम् इति रूपसिद्धेः जनिग्रहणं व्यर्थम् इत्यत आह स्वरार्थ इति। पूर्वम् अर्हे कृत्य तृचश्च इति सूत्रं खलु पठितं। तस्य अर्थः दृष्टः अस्माभिः। तत्र यद्यपि कौमुद्यां तु च लिङ् इत्येव उक्तं, परन्तु अर्हे कर्तरिवाच्ये गम्यमाने वा विकल्पेन धातोः कृत्य चः प्रत्ययाः भवन्ति, चकारा लिङ् च। कौमुद्यां तत्र त्वं कन्यां वहेः, त्वं त्वया कन्या वोढव्या इति मया तत्र प्रत्ययः उक्तः आसीत्। सम्यक्। तर्हि प्रकृते किं कथयन्नस्ति किं पश्यन्तु। अर्हे कृत्य तृचश्च ननु इत्यतः पुनः पठामः। अर्हे कृत्य तृच इति अर्हे अपि जनेर्ण्यता अपि जन्यम् इति रूपसिद्धेः जनिग्रहणं व्यर्थम् इति। परन्तु ण्यता अपि जन्यं नाम ण्यत् अत्र यदि स्यात् तर्हि जन् ण्य उपधावृद्धिः कथं वार्यते? ण्यति परतः उपधावृद्धिः स्यात् खलु, अतः ण्यता अपि सिद्धिः स्यात् इति यदुच्यमानं वर्तते तद् कथं वा उच्यमानम् अस्ति इति द्रष्टव्यं वर्तते। तत्त्वबोधनिकारः किमपि कथयति वा? तकहसने शशुहिंसायां यते याचने यत्तु केचिच्छंसति सानुस्वारं पठन्ति तदुपेक्ष्यम् वृषंसु दुहाण्यतः इति सूत्र अविरोधेन शंसेर्ण्यतः एव स्वीकर्तव्यत्वात् अस्तु। परन्तु अर्हे कृत्य तृचश्च इति अर्हेऽपि जनेः ण्यता अपि अर्हार्थे अपि जनेः जनेर्ण्यता अपि इति यदुच्यमानं वर्तते तत् जन्यम् इति न सिद्धेत् इति मम विप्रतिपत्तिरस्ति। अत्र शङ्का वा अस्ति न? तथा चेत् प्रकृते परन्तु इदं मूले एव उक्तम् अस्ति खलु, जनेर् यद्विधिः स्वरार्थः। सत्यं सत्यम्, अयं सर्वविचारः अस्ति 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 मूले अस्ति। पश्यन्तु, मूले अग्रे एव पठनीयः अस्ति। किं ण्यतापि रूपसिद्धेः न च वृद्धिप्रसङ्गः जनिवध्योश्च इति निषेधः पूर्वं। सत्यं सत्यं, वृद्धिनिषेधः पूर्वं पठितः अस्ति खलु। सम्यक् सम्यक्। तर्हि किमर्थम् अत्र नाम ण्यतासिद्धिः जायते, उत्तमं, परन्तु तर्हि अत्र किमर्थः पाठः? तस्य जनि धातोः अत्र ग्रहणं कुतः व्यर्थं खलु इत्यतः आह किमाह स्वरार्थ इति मूले उक्तं खलु। जनेर् यद्विधिः स्वरार्थः ण्यतापि रूपसिद्धेः न च वृद्धिप्रसङ्गः जनिवध्योश्च निषेधः। व्याख्याता कथयति यतो नावः इति आद्युदात्तार्थः इत्यर्थः। नाम आद्युदात्तस्वरः अत्र अपेक्षितः जन्धातोः यदन्तस्य, स च यति सति एव सिद्ध्यति, न तु ण्यति सति इति भावः। केन? यतो नावः इत्यनेन। यतो नावः इति च षष्ठाध्यायस्य प्रथमे पादे स्वरविशेषः वर्तते। नाम विशेषं कथयति सूत्रमिदं। यत् प्रत्ययान्तस्य द्वचः आदुदात्तः नावं विना इति उच्यते। तत्सर्वमग्रे अस्माभिः पठिष्यते। एवं खलु व्याख्याता अग्रे कथयति ननु ण्यति उपधा वृद्धिः स्यात्। तदेव या शङ्का मम जाता आसीत्। अग्रे कथयति अतस्तदभावार्थमिह जनेर्यद्विधिः अस्तु इत्याशङ्क्य निराकरोति न च वृद्धिप्रसङ्गः इति। कुतः जनिवध्योश्च पूर्वं जनिवध्योश्च इति वृद्धिनिषेधः अस्माभिः सुष्ठुः पठितः अस्ति एव। सम्यक् इति भावः। समीचीनं। ततः वार्तिकमत्र पठ्यते। व्याख्याता वार्तिकं प्रति इङ्गितं करोति। हनो वेति मूले पश्यामश्चेत् हनो वा यद्वधश्च वक्तव्यः इति। कोऽर्थः? हन्धातोः यद्वा स्यात्, हनो वा यत् वधश्च वक्तव्यः। अग्रे कथयति व्याख्याता प्रकृतेः वधादेशश्च इत्यर्थः। हन्धातोः
यत् इति प्रत्ययः विकल्पेन हन् धातोः यद्वा वधादेशश्च वक्तव्यः वदिति आदेशः अपि वक्तव्यः इति भावः। तर्हि रूपं किं? वध्यः कर्मणि। अग्रे कथयति मूले पक्षे इति व्याख्याता कथयति मूले च पश्यामः पक्षे वक्ष्यमाणो ण्यत् एवं खलु कथयति यदभावपक्षे इत्यर्थः। अग्रे कथयति घात्यति कथयति ण्यति हनस्थो चिण्मलोः इति नस्यतः कुत्वम् उपधः वृद्धिः एवं खलु नकारस्य तकारः भवति ततः च कुत्वं भवति एवं खलु होहन्ते णन्येषु इत्यनेन कुत्वं भवति अतः हकारस्य घकारः लभ्यते। हकारस्य च तकारः हनस्थो चिण्मलोः इत्यनेन भवति घत् य उपधः वृद्धिः अतो उपधायाः इत्यनेन घात् य घात्या इति तत्र रूपं सिद्धं भवति। अग्रे कथयति वधादेशस्तु यत्सन्नियोगशिष्टत्वान्नेति भावः। एवं खलु वधादेशः यः वर्तते सः तु यत्सन्नियोगशिष्टः एव नाम यति परतः एव भवति एवं खलु हनो वा यद्वधश्च यत् इति यस्मिन् पक्षे नास्ति तस्मिन् पक्षे वधादेशोऽपि न भवति इति उच्यते। अपि च किमुक्तं पक्षे वक्ष्यमाणः यत् रुहलोर्णित् इत्यनेन सः यत् वक्ष्यते परन्तु सद्यः अत्र विकल्पचर्चा अस्ति अतः तत्सम्बद्धः चर्चा अपि अत्र एव ग्रन्थकारेण कृता वर्तते इति भावः। सम्यक् ततः एतद् वार्तिकगतः विशेषः एतत् सूत्रगतः च विशेषः एतावानेव अत्र भवति। इदानीम् अग्रिमं सूत्रं वयं पश्यामः। अग्रे सूत्रं भवति पोरदुपधात् इत्यस्ति। तत्र पोः इति पञ्चम्यन्तं पदं भवति पञ्चमी विभक्तेः एकवचनान्तं भवति। अदुपधात् इत्यपि पञ्चम्यन्तं भवति। पोः इत्येतस्यैव विशेषणं वर्तते। पु इत्येतस्य पञ्चमी भवति पोः पवर्गः विवक्षितः पु इत्यनेन। अत् उपधः यस्य सः अदुपधः तस्मात् अदुपधात् इति प्रकृते पञ्चम्यन्तम् इदं पदं भवति। बहुव्रीहिः च समासः प्रकृते भवति। तत्र धातोः प्रत्ययः परश्च इति अनुवर्तते अचो यत् इत्यतः यत् इति च अनुवर्तते। सूत्रार्थः द्रष्टव्यः। पवर्गान्तात् उपधात् पवर्गान्तात् अदुपधात् यत् स्यात्। धातुः यदि पवर्गान्तः अदुपधश्च तर्हि तस्मादपि यत् प्रत्ययः भवति णितोपवादः इत्युक्तवान् खलु। नाम अत्रापि हलन्तेभ्यः धातुभ्यः णित् प्राप्तः नाम हलन्तत्वात् धातोः णित् प्राप्तः भवति परन्तु तस्य अयम् अपवादः भवति इत्यर्थः। समीचीनम्। तत्र उदाह्रियते शप्यं लभ्यं शप धातुः वर्तते आक्रोशार्थकः लभधातुः च प्राप्त्यर्थकः। तस्मात् सः अदुपधोऽपि वर्तते पवर्गान्तोऽपि वर्तते। एवमेव लभ् इति धातुः अदुपधोऽपि वर्तते पवर्गान्तोऽपि वर्तते। अतः तस्मात् यत् इति प्रत्ययः भवति शप्यं लभ्यम् इति रूपद्वयं तत्र भवति इति भावः। समीचीनम्। ततः व्याख्याता अग्रे कथयति नाम अग्रे अत्र कश्चन विशेषः उच्यते। ननु शप्यं लभ्यम् इत्यत्र रुहलोर्ण्यत् इति कदाचित् ण्यदपि स्यात्। कुतः कथयति यत् ण्यतोः असारूप्येण अनयोः सारूप्यं नास्ति। ण्यति तु णकारतकारौ भिन्नौ णकारतकारौ स्तः यति तु तौ न ण्यति तु णकारः भिन्नः अस्ति यति तु णकारः नास्ति खलु। अथवा ण्यति तु णकारः अतिरिक्तः अस्ति यति तु णकारः अतिरिक्तः नास्ति एवं खलु।
कथयति यत्र ण्यतोः असारूप्येण वासरूप इत्यस्य नाम वासरूपो स्त्रियाम् इत्यस्य प्रवृत्तेः इत्यत आह नानुबन्धकृतम् असारूप्यमिति। अयं विषयः पूर्वं चर्चितः अस्ति, अतः तस्य विषयस्य नाम व्याख्यायां चर्चितः, अतः तस्य विषयस्य प्रकृते आवृत्तिरिव अस्ति इति चिन्तयन्तु भवन्तः। परन्तु मूले न पठितः, मूले तु अधुनैव पठ्यमानः अस्ति। व्याख्याता कथयति वासरूपसूत्रे भाष्ये स्थितमिदं तस्य अर्थं च कथयति अनुबन्धविनिर्मुक्तस्यैव असारूप्यं विवक्षितमित्यर्थः। प्रकृते च यत्र ण्यतोः अनुबन्धरहितयोः सारूप्यात् वासरूपविधेः अप्रवृत्तेः शप्यमित्यादौ ण्यदपवादः यदेवेति भावः इति भावः। सारूप्यं प्रकृते वर्तते, असारूप्यं नास्ति, यतः अनुबन्धविनिर्मुक्तस्य प्रत्ययस्वरूपस्य एव अस्माभिः निर्णयः कर्तव्यः, सारूप्यम् अस्ति वा न वा इति। समीचीनम्। अतएव मूले तद् उक्तमेव नानुबन्धकृतम् असारूप्यम् अतो णित् तव्यदादयस्तु स्युरेव। तव्यदादयः तु भवन्त्येव। शप्तव्यम्, एवं खलु, शपनीयं, लभ्यं, लब्धव्यं, लभनीयम् इत्यादयः तु भवन्त्येव इति भावः। यतः तत्र सरूपता नास्ति, असरूपता अस्ति, अतः विकल्पेन अपवादः सः विधिः भवति इति भावः। समीचीनम्। इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। इदानीं लभधातोः प्रसङ्गः वर्तते पूर्वदुपधात् इति कारणात्, तस्य उदाहरणं दत्तं लभ्यम् इति। तत्र यकारादौ प्रत्यये परतः विशेषः उच्यमानः वर्तते। तदर्थम् अग्रे सूत्रं साप्तमिकं सप्तमाध्यायस्थं सूत्रम् इत्यर्थः पठ्यते। किं तद्? आम्, आङो यि इत्यस्ति। सूत्रे आङः इति पञ्चम्यन्तं भवति, पञ्चमीविभक्तेः एकवचनान्तं भवति। यि इति सप्तम्यन्तं भवति, सप्तमीविभक्तेः एकवचनान्तं भवति। तत्र इदितो नुम् धातोः इत्यतः नुम् इत्यनुवर्तते। व्याख्याता तत् कथयन्नस्ति इदितो नुम् धातोः इत्यतः नुमिति लभेश्च इत्यतः लभेरिति चानुवर्तते। तदाह आङः परस्य इति मूले पश्यन्। आङः परस्य लभेर्नुम् स्यात् यादौ प्रत्यये विवक्षिते। तर्हि एतादृशार्थकरणद्वारा किं ज्ञायते? यत् यकारादिः प्रत्ययः यदा विवक्ष्यते, न तु परतः भवति एव इति तत्र अवगन्तव्यम् इति भावः। एवं खलु, यकारादौ प्रत्यये विवक्षिते इति उच्यते तत्र। समीचीनम्। अस्तु, पश्यामः किमर्थम् एतादृशः अर्थः कृतः वर्तते, किं स्वारस्यम् एतादृशे अर्थकरणे, तत्सर्वं ज्ञास्यते। व्याख्याता कथयति विवक्षिते इति कथयति यीति विषयसप्तमीति भाष्ये स्पष्टं। नाम विषयसप्तमी कारणात् एतादृशः अर्थः अत्र लभ्यते। निमित्तसप्तमी तु प्रकृते नास्ति इति भावः। सम्यक्। कथयति विवक्षिते इत्यस्य प्रयोजनमाह। विवक्षिते इति कुतः उक्तं, तस्य किं प्रयोजनम् इति उच्यते। तच्च प्रयोजनं सविस्तरं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव अस्माभिः उपसंहृतिं प्रति नीयते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्तिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः
प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च कृदन्ते कृत्यप्रकरणस्यास्य तृतीयः एष पाठः अस्माकं क्रमे सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यस्तत्र।